Hello, hello everyone. My name is Pranit Gora TK. I am studying in 12th standard. I will repeat Bhagavad Gita. Om Srimad Bhagavad Gita Atha Dvagashodhyayah Bhakti Yogaha Arjuna Vacha एवं सततयुक्ताये भक्ता स्वां पर्युपासते ये चाप्रेक्षरमव्यक्तं तेषां के योगमित्तमाः श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धयां परयोपेताः ते मे युक्ततमा मताः ये त्र्यक्षरमनिर्देशम् अव्यक्तं सुप्तचेतसम् अव्यक्तायदिग्दुक्तं देववग्धिरव्याप्यते एको सर्वाणि कर्माणि मयि सन्न्यस्म मत्पराः अनन्यमययोगेन माम्यायङ्ग उपासते तेषामहं समुद्धर्ता वित्तिसंसारसागरात् भवानि न चिरपार्था मय्यावेचितचेतसां मय्ये मरणादस्व मयि बुद्धिं निवेशय नियशिष्यसि मय्येवात भूतं न मञ्चया अथ चित्तं समाधातुं वशन्नोऽसि स्थिरम् अभ्यासयोगेन ततो मामिच्छातुं धनञ्जय अभ्यासेक्षमग्धोऽसि मत्कर्मं नमोपवा मत्तत्कर्माणि कर्माणि कुर्वं सिद्धिर्वाप्स्यसि अथ यदभ्यासतोऽसि कर्तुमत्यो ममासितः सर्वकर्मपरित्यागं तदुदय तत्त्ववान् श्रीयोगी ज्ञानाभ्यास ज्ञानं विशिष्यते ज्ञानकर्मपरित्यागः ज्ञानञ्चान्ति अनन्तरम् अद्वेषः सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः योगी तत्त्वनिश्चयः मयि अर्पितमनोबुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो विजयते लोको लोकानो विजयेचयः हर्षमर्षभयोगैः मुक्तो यक्षस्मे प्रियः अनुपेक्षा सुतिद्रक्षा उदासीनो व्यतं यथा सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः